सौराष्ट्रदेशे विशदेतिरम्ये ज्योतिमर्यं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावर्तिनं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्गे तुलाद्रितुङ्गेऽपि मुदा वसन्तं तमर्जुनं मल्ले पूर्वमेकं नमामि संसाररसमुद्रसमन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहासुरेशं कावेरिकान्मर्दयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातुपुरे वसन्तं ओंकारवीशं शिवमेकमेरे पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपदं श्रीवैद्यनाथं तमहं नमामि। याम्ये सतङ्गे नगरेतिरम्ये विभूतिसङ्गं विविधैस्य भोगे सदैक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। आदिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रे सुरासुरैः च महोर्गधै वेदारमीशं शिवमेकमेघे सार्धिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यदेर्शनात्माकमाशुनाशं दयातीतं तं वदमीशमेघे सुताम्रफले जलराशियोगे निबध्य सेतुं विशिष्टैर्शङ्खै श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि। यं डाकिनीशाकिनिकासमाजे निषेव्यमाणं पिशिताशनशै सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापविन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। लीलापुरे रम्यो विशालकेश्मी सम्मूलसन्तं च जगदेड्यं वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिमर्यद्वादशलिङ्गिकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनोज्योतिभक्तिं फलां तदलोक्यनिजं भजे च इति द्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्।